ओम विष्णुपञ्जरिस्तोत्रम् ओमस्य श्री विष्णुपञ्जरिस्तोत्रमन्त्रस्य नारद ऋषिः अनुष्टुप् छन्दः श्री विष्णुः परमात्मा देवता अहं बीजं सोऽहं शक्तिः ह्रीं कीलकं मम सर्वदेह रक्षार्थं जपे विनियोगः ध्यानं परं परस्मात् प्रकटेरनादि मेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्य नमामि विष्णुं जगदेकनाथं विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिर्किन्तनं त्रिपुरं दह्यमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठे चैव तु माधवः वामपार्श्वं तथा विष्णु दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशस्य नासिके नेत्रे नारायणो रक्षे ललाटं गरुणध्वजः कपिलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषाम् अङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्याम् ईशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्ठोऽहं विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे नदीषु चारणे चैव चोरव्याघ्रभयेषु च डाकनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वरः रक्षन्तु देवताः सर्वाः ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च शर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षे सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च शूरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णु स्तोत्रार्थ संपदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेद्यस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयमेव
विश्वमयं जगत् इति श्री ब्रह्मांड पुराणे इंद्रनारद संवादे विष्णु पंजर स्तोत्रम संपूर्णम्। ओम विष्णवे नमः। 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 ओम विष्णु पंजर स्तोत्रम। ओम अस्य श्री विष्णु पंजर स्तोत्र मंत्रस्य नारद ऋषिः अनुष्टुप छन्दः। श्री विष्णु परमात्मा देवता अहं बीजं सोऽहं शक्ति ह्रीं कीलकं मम सर्वदेह रक्षार्थं जपे विनियोगः ध्यानं परं परस्मात् प्रकृतेरनादि मेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्य नमामि विष्णुं जगदेकनाथं विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिर्किन्तनं त्रिपुरं दह्यमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठे चैव तु माधवः वामपार्श्वं तथा विष्णु दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशस्य नासिके नेत्रे नारायणो रक्षे ललाटं गरुणध्वजः कपिलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषाम् अङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्याम् ईशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्ठोऽहं विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे नदीषु चारणे चैव चोरव्याघ्रभयेषु च डाकनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वरः रक्षन्तु देवताः सर्वाः ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च शर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षे सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पकः स्त्रीहन्ता बालघाती च शूरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णु स्तोत्रार्थ संपदा यस्त्विदं पठते स्तोत्रं विष्णु पंजरमुत्तमम्
प्रियतमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेद्यस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् इति श्री ब्रह्मांड पुराणे इंद्रनारद संवादे विष्णु पंजर स्तोत्रम संपूर्णम्। ओम विष्णवे नमः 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 ओम विष्णु पंजर स्तोत्रम्। ओम अस्य श्री विष्णु पंजर स्तोत्र मंत्रस्य नारद ऋषिः अनुष्टुप् छन्दः श्री विष्णु परमात्मा देवता अहं बीजं सोऽहं शक्ति ह्रीं कीलकं मम सर्वदेह रक्षार्थं जपे विनियोगः ध्यानं परं परस्मात् प्रकृतेरनादि मेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्य नमामि विष्णुं जगदेकनाथं विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिर्किन्तनं त्रिपुरं दह्यमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठे चैव तु माधवः वामपार्श्वं तथा विष्णु दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशस्य नासिके नेत्रे नारायणो रक्षे ललाटं गरुणध्वजः कपिलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषाम् अङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्याम् ईशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्ठोऽहं विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे नदीषु चारणे चैव चोरव्याघ्रभयेषु च डाकनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वरः रक्षन्तु देवताः सर्वाः ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च शर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षे सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पकः स्त्रीहन्ता बालघाती च शूरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णु स्तोत्रार्थ संपदा
यस्त्विदं पठते स्तोत्रम् विष्णुपञ्जरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेद्यस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् इति श्री ब्रह्मांड पुराणे इंद्रनारद संवादे विष्णुपञ्जरस्तोत्रं सम्पूर्णम्। ओम विष्णवे नमः। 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 ओम विष्णुपञ्जरस्तोत्रम्। ओम अस्य श्री विष्णुपञ्जरस्तोत्रमन्त्रस्य नारद ऋषिः अनुष्टुप् छन्दः। श्री विष्णु परमात्मा देवता अहं बीजं सोऽहं शक्तिः ह्रीं कीलकं मम सर्वदेह रक्षार्थं जपे विनियोगः ध्यानं परं परस्मात् प्रकृतेरनादिमेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्य नमामि विष्णुं जगदेकनाथं विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिर्किन्तनं त्रिपुरं दह्यमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठे चैव तु माधवः वामपार्श्वं तथा विष्णु दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशस्य नासिके नेत्रे नारायणो रक्षे ललाटं गरुणध्वजः कपिलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषाम् अङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्याम् ईशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्ठोऽहं विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे नदीषु चारणे चैव चोरव्याघ्रभयेषु च डाकनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वरः रक्षन्तु देवताः सर्वाः ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च शर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षे सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पकः स्त्रीहन्ता बालघाती च शूरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते
लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णु स्तोत्रार्थ संपदा यस्त्विदं पठते स्तोत्रं विष्णु पंजरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेद्यस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् इति श्री ब्रह्मांड पुराणे इंद्रनारद संवादे विष्णु पंजर स्तोत्रम संपूर्णम्। ओम विष्णवे नमः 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 ओम विष्णु पंजर स्तोत्रम्। ओम अस्य श्री विष्णु पंजर स्तोत्र मंत्रस्य नारद ऋषिः अनुष्टुप् छन्दः श्री विष्णु परमात्मा देवता अहं बीजं सोऽहं शक्तिः ह्रीं कीलकं मम सर्वदेह रक्षार्थं जपे विनियोगः ध्यानं परं परस्मात् प्रकटेरनादिमेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्य नमामि विष्णुं जगदेकनाथं विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिर्किन्तनं त्रिपुरं दह्यमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठे चैव तु माधवः वामपार्श्वं तथा विष्णु दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशस्य नासिके नेत्रे नारायणो रक्षे ललाटं गरुणध्वजः कपिलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषाम् अङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्याम् ईशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्ठोऽहं विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे नदीषु चारणे चैव चोरव्याघ्रभयेषु च डाकनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वरः रक्षन्तु देवताः सर्वाः ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहः
सिंहश्च शरवतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षे सर्वमेव जनार्दनः रोगविघ्न हतश्चैव ब्रह्मः गुरुतल्पकः स्त्रीहन्ता बालघाती च शूरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णु स्तोत्रार्थ संपदा यस्त्विदं पठते स्तोत्रं विष्णु पंजरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेद्यस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालां मालाकुले विष्णुः सर्वं विष्णुमयं जगत् इति श्री ब्रह्मांड पुराणे इंद्रनारद संवादे विष्णु पंजर स्तोत्रम संपूर्णम्। ओम विष्णवे नमः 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 ओम विष्णु पंजर स्तोत्रम्। ओम अस्य श्री विष्णु पंजर स्तोत्र मंत्रस्य नारद ऋषिः अनुष्टुप् छन्दः श्री विष्णु परमात्मा देवता अहं बीजं सोऽहं शक्तिः ह्रीं कीलकं मम सर्वदेह रक्षार्थं जपे विनियोगः ध्यानं परं परस्मात् प्रकटेरनादिमेकं निविष्टं बहुधा गुहायां शरबालयं सर्वचराचरस्य नमामि विष्णुं जगदेकनाथं विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिर्किन्तनं त्रिपुरं दह्यमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठे चैव तु माधवः वामपार्श्वं तथा विष्णु दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलम् माधवः कर्णमूले तु ऋषिकेशस्य नासिके नेत्रे नारायणो रक्षे ललाटं गरुणध्वजः कपिलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषाम् अङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्याम् ईशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्ठोऽहं विचरामि महीतले राजद्वारे
पथे घोरे संग्रामे शत्रु संकटे नदीषु चारणे चैव चोर व्याघ्र भयेषु च डाकनी प्रेत भूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वरः रक्षन्तु देवताः सर्वाः ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च शर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षे सर्वमेव जनार्दनः रोगविघ्न हतश्चैव ब्रह्मः गुरुतल्पकः स्त्रीहन्ता बालघाती च शूरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णु स्तोत्रार्थ संपदा यस्त्विदं पठते स्तोत्रं विष्णु पंजरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेद्यस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालां मालाकुले विष्णुः सर्वं विष्णुमयं जगत् इति श्री ब्रह्मांड पुराणे इंद्रनारद संवादे विष्णु पंजर स्तोत्रम संपूर्णम्। ओम विष्णवे नमः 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 ओम विष्णु पंजर स्तोत्रम्। ओम अस्य श्री विष्णु पंजर स्तोत्र मंत्रस्य नारद ऋषिः अनुष्टुप् छन्दः श्री विष्णु परमात्मा देवता अहं बीजं सोऽहं शक्ति ह्रीं कीलकं मम सर्वदेह रक्षार्थं जपे विनियोगः ध्यानं परं परस्मात् प्रकटेरनादि मेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्य नमामि विष्णुं जगदेकनाथं विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिर्किन्तनं त्रिपुरं दह्यमानस्य हरस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठे चैव तु माधवः वामपार्श्वं तथा विष्णु दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलम् माधवः कर्णमूले तु ऋषिकेशस्य नासिके नेत्रे नारायणो रक्षे ललाटं गरुणध्वजः कपिलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषाम् अङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्ये
नित्यं माधवोऽवतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्याम् ईशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्ठोऽहम् विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे नदीषु चारणे चैव चोरव्याघ्रभयेषु च डाकनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वरः रक्षन्तु देवताः सर्वाः ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च शर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षे सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पकः स्त्रीहन्ता बालघाती च शूरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थ संपदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेद्यस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालां मालाकुले विष्णुः सर्वं विष्णुमयं जगत् इति श्री ब्रह्मांड पुराणे इंद्रनारद संवादे विष्णुपञ्जर स्तोत्रं सम्पूर्णम्। ओम विष्णवे नमः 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 ओम विष्णवे नमः।